वेलकम टू ईपीजी पाठशाला। ईपीजी पाठशालायां भवतां सर्वेषां स्वागतम्। अहं पंकजकुमार व्यासः हरियाणा संस्कृत विद्यापीठ बगोलायां व्याकरण विभागे सहायकाचार्य रूपेण नियुक्तोऽस्मि। अद्य भवतां पुरतः परमलघुमञ्जुषा इति ग्रन्थे द्वितीयः पाठः भवति शक्तिस्वरूपमिति। तदाधारीकृत्य अध्यापयिष्यामि। तत्र प्रथमं प्रकरणम् अस्मिन् ग्रन्थे शक्तिनिरूपणमिति। तत्र शक्तिस्वरूपे नैयायिकानां वैयाकरणानां मीमांसकानां एवं सर्वेषां भेदादिकं वर्तते। एवञ्च अद्यतनपाठे शाब्दबोधे कार्यकारणभावपरिचयः, नैयायिक मते शक्तिः नाम का, तस्य खण्डनं, शक्तेः सामान्यपरिचयः, एतत् सर्वम् अद्यतनपाठे अध्यापयिष्यामि। इतः प्राक्तनपाठे भवद्भिः ज्ञातं यद् ग्रन्थकारः शक्तेः निरूपणात् प्राक् स्फोटस्य प्रस्तावं प्रथमं कृतवान्। यतः वृत्तेः आश्रयभूतः स एव स्फोटात्मकः शब्दः भवति। तस्य च वृत्त्याश्रयभूतस्य स्फोटात्मकस्य वाक्यरूपशब्दस्य च वाचकत्वं भवति इत्यपि तत्र निरूपितम् आसीत्। स च शब्दः उच्चरिते सति कञ्चित् बोधं जनयति इति सर्वेषामपि अनुभवसिद्धं। यथा घट इति शब्दोच्चारणे कस्यचित् कम्बुग्रीवादिमतः पदार्थस्य बोधः भवति। शब्दात् जायमानं तादृशं बोधं प्रति शब्दनिष्ठायाः वृत्तेः ज्ञानं कारणं भवति। सा च वृत्तिः नाम शक्तिः त्रिविधा। तस्याश्च शक्तेः स्वरूपमपि भिन्न भिन्न शास्त्रकाराः स्वस्वशास्त्रानुसारेण भिन्नं भिन्नं वदन्ति इति एतेषां विषयाणां ज्ञानं भवतामनेन पाठेन भविष्यति। तदनु अस्मिन्नेव पाठे शाब्दबोध विषये कार्यकारणभावः कश्चित् कल्पितः। तस्य स्वरूपम् उक्त्वा तत्र पदकृत्यम् इत्येतत् सर्वं विस्तरेण वयं पठामः। अधुना वृत्त्याश्रयः शब्दः स्फोटात्मकः इति कृत्वा स्फोटस्य परिचयः पूर्वतनपाठे भवद्भिः ज्ञातं। तत्र बीजं किं, वृत्त्याश्रयत्वात् स्फोटस्य स्फोटात्मकशब्दस्य प्रथमं प्रस्तावं कृत्वा शक्तिनिरूपणे अग्रे तावत् शक्तेः स्वरूपम् इत्यादिकं सर्वं वक्ष्यति ग्रन्थकारः। तत्र प्रसङ्गात् यदा स्फोटात्मकः शब्दः इत्येतत् सर्वं यदा निरूपितं तस्मिन्नेव प्रसङ्गे शब्दस्य प्रामाण्यमपि स्थापयति, उपस्थापयति। तथा हि लोके प्राधान्येन हि प्रमात्मकस्य यथार्थभूतस्य ज्ञानस्य सिद्धये चत्वारि करणानि सम्मतानि। तानि प्रत्यक्षम्, अनुमानम्, उपमानं, शब्दश्चेति। यथा न्यायसूत्रकारेण गौतमेन उक्तं प्रत्यक्षानुमानोपमान शब्दाः प्रमाणानि। तत्र प्रमायाः करणं प्रमाणमिति प्रमाणलक्षणम् उक्तं। प्रमा च यथार्थज्ञानं, तस्य यत् करणं तत् प्रमाणम् इति प्रमायाः करणमिति लक्षणे समन्वयः। वैयाकरणैः एतैः सह अर्थापत्तिः, अनुपलब्धिः, अभ्यासः, अदृष्टश्चेति चत्वारि प्रमाणानि अधिकतया स्वीकृतानि। एवं अन्यैः शास्त्रान्तरीयैः स्वस्वमतरीत्या अधिकानि न्यूनानि वा प्रमाणानि स्वीकृतानि वर्तन्ते। तथापि
प्रत्यक्ष अनुमान उपमान शब्दाः एतानि चत्वारि प्रमेय सिद्धये प्राधान्यं भजन्ते इति कृत्वा न्यायसूत्रकारस्य गौतमस्य वचनम् अत्र ग्रन्थे उद्धृतं ग्रन्थकारेण। वृत्त्याश्रयः शब्दः इति पूर्वमेव उक्तं, स च शब्दः प्रमाणेष्वपि अन्तर्भवति। अत्र जिज्ञासा जायते यत् किं येन केनचित् प्रयुक्तः सर्वोऽपि शब्दः प्रमाणं वा इति चेत् सर्वोऽपि शब्दः प्रमाणतया अस्माभिः नैव अङ्गीक्रियते। तर्हि कीदृशः शब्दः प्रमाणं स्यात् इत्युक्तौ आप्तोपदेशरूपः शब्दः एव प्रमाणम्। यतः शब्दलक्षणमपि नैयायिकैः आप्तवाक्यं शब्दः इति क्रियते। तस्मात् आप्तोपदेशरूपः शब्दः एव प्रमाणं भवितुमर्हति। कोऽयम् आप्तो नाम इति चेत् आप्तस्तु अनुभवेन स्वानुभूतज्ञानद्वारा वस्तुतत्वस्य पदार्थानां वास्तविकज्ञानस्य सर्वतोभावेन निश्चयवान् इदमित्थम् इति निश्चितसिद्धान्तवान् न तु संशयेन भ्रान्तः, स एव आप्तः। रागादिवशादपि अर्थात् विषयासक्त्या मोहलोभद्वेषादिवशादपि यः नान्यथावादी मिथ्यावादी न भवति स एव चरकशास्त्रे आचार्येण पतञ्जलिना आप्त इति रूपेण स्वीकृतः। तस्मात् लोके एतादृशेन आप्तेन नाम शिष्टेन प्रयुक्तः शब्दः एव प्रमाणं, वैदिकन्तु सर्वमपि वाक्यं प्रमाणमिति ज्ञातव्यम्। अधुना शब्दप्रामाण्यं निरूप्य एतदुत्तरं शाब्दबोधे कार्यकारणभावविचारः प्रस्तूयते। शब्दोऽपि ज्ञानं जनयति, अतः ज्ञानजनकत्वेन तस्य प्रमाणत्वम् इति अधुनैव इतः प्राक् निरूपितम्। शब्दाज्जातः शाब्दः इति स च असौ बोधश्चेति शाब्दबोधः इति व्युत्पत्त्या शब्दे उच्चरिते सति कश्चित् बोधो भवत्येव। यथा घटशब्दोच्चारणे कश्चित् पदार्थः कम्बुग्रीवादिमान् बुद्धौ उपस्थितः भवति। तत्र घटशब्दोच्चारणे घटपदवाच्यस्य कम्बुग्रीवादिमतः एव उपस्थितिः न तु पटपदवाच्यस्य तन्तुसमवेतस्य। लोके सर्वमपि कार्यं प्रति किमपि कारणं भवति। यथा दाहं प्रति वह्निः कारणं, घटं प्रति दण्डः कारणम् इत्यादि कार्यकारणभावः कश्चित् स्वीक्रियते। वह्निः नास्ति चेत् दाहः नैव जायते, वह्निसत्त्वे तु जायते। एवञ्च कारणसत्त्वे हि कार्यम् उत्पद्यते, कारणाभावे तु कार्यं नैव उत्पद्यते इति अन्वयव्यतिरेकनियमेन इदं सिद्धं भवति यत् शब्दश्रवणमात्रेण न कस्यचिदपि बोधो भवेत्, तत्र अवश्यं केनापि कारणेन भाव्यम्। तर्हि शाब्दबोधरूपकार्यं प्रति किं कारणम् इति जिज्ञासायां कश्चित् कार्यकारणभावः अस्माभिः कल्प्यते। तदित्थं तद्धर्मावच्छिन्न विषयकशाब्दबुद्धित्वावच्छिन्नं प्रति तद्धर्मावच्छिन्न निरूपित वृत्तिविशिष्टज्ञानं हेतुः इति शाब्दबोधे कार्यकारणभावस्य स्वरूपम्। अत्र इदं किञ्चित् ज्ञातव्यं भवद्भिः। यद्धर्मावच्छिन्नं लक्ष्यं सः धर्मः लक्ष्यतावच्छेदकः। एवं यो धर्मः यस्यामवच्छेदकः सः तेन धर्मेण अवच्छिन्नः। यथा घटः लक्ष्यः, तत्र विद्यमानः धर्मः घटत्वं, तथा च यद्धर्मावच्छिन्नः लक्ष्यः घटत्वधर्मावच्छिन्नः घटः, तस्मात् सः धर्मः घटत्वाख्यः धर्मः लक्ष्यतावच्छेदकः। एवं यो धर्मः घटत्वाख्यः धर्मः यस्यावच्छेदकः घटस्य अवच्छेदकः
सः घटः तेन धर्मेण नाम घटत्वाख्येन धर्मेण अवच्छिन्नो भवति। अनया रीत्या उक्तस्य परिष्कृत कार्यकारण भावस्य समन्वयः इत्थं घट इति उच्चरिते अयं घटः इति बोधः जायते। अत्र घट इत्यस्य यो धर्मः घटत्वं तेन अवच्छिन्नः घटः तद्विषयक शाब्द बुद्धित्वावच्छिन्नः नाम घट विषयक शाब्द बुद्धित्वावच्छिन्नः यः शाब्दबोधः घटोऽयम् इति तं प्रति नाम तं शाब्दबोधं प्रति तस्य घटस्य यः धर्मः घटत्वं तेन अवच्छिन्नः घटः तन्निरूपिता या वृत्तिः घटत्ववृत्तिः तस्याः विशिष्टं ज्ञानं कारणं भवति। एवञ्च घटत्वविशिष्टो यं घटः इति बोधो भवति घटशब्दात् इति परिष्कृत कार्यकारणभावेन अस्माभिः ज्ञातम्। अतः घटपदात् पटविषयको बोधो न भवति। अत्र मध्ये कश्चन प्रश्नः भवति, शब्दश्रवणानन्तरं शब्दनिरूपितवृत्तेः ज्ञानवतः एव पुरुषस्य बोधो जायते उत वृत्तिज्ञानरहितस्य पुरुषस्यापि? अत्र इदं समाधानं, शब्दश्रवणानन्तरं शब्दनिरूपितवृत्तेः ज्ञानवतः एव पुरुषस्य बोधो जायते न तु वृत्तिज्ञानरहितस्य पुरुषस्यापि। तादृशस्य पुरुषस्य शब्दश्रवणानन्तरं वृत्तिविशिष्टज्ञानाभावेपि यदि शाब्दबोधः संभवेत् तर्हि शब्दस्यैव प्रमाजनकत्वेन सर्वैः शब्दैः समेषां श्रोतॄणां बोधो जायेत। अयं हि उक्तकार्यकारणभावात् स्वीकारात् लब्धो अर्थः। तथा च शाब्दबोधं प्रति वृत्तिविशिष्टज्ञानं कारणमिति फलितम्। अत्र इदम् अवधेयं यद् यथा दाहं प्रति वह्नेः स्वरूपेण कारणत्वं तद्वत् वृत्तेः शाब्दबोधं प्रति स्वरूपेण कारणत्वं नास्ति। तथा सति सर्वेषामेव बोधापत्तिः स्यात्। अस्य पूर्वोक्तस्य अयमाशयः ज्ञानविषयीभूतायाः एव वृत्तेः कारणत्वं। यतः घटपदनिष्ठवृत्तिम् अजानतः पुरुषस्य अर्थात् यः घटपदवाच्यं न जानाति तादृशस्य घटपदश्रवणेऽपि बोधः नैव भवति। एवमेव तत्तद्विषयकशाब्दबोधं प्रति तद्वन्निरूपितवृत्तिज्ञानस्य कारणत्वाङ्गीकारादेव गुड इति पदस्योच्चारणे प्रकारतया मधुरत्वस्य न भानं शाब्दबोधे इति समर्थसूत्रभाष्यमपि संगतं भवति। केयं प्रकारता विशेष्यता इत्युक्ते एवं ज्ञायताम् यत् अयं घटः इति श्रवणे अयं पुरोवर्ती पदार्थः घटः अस्ति इति ज्ञानं भवति। अत्र ज्ञाने पुरो विद्यमानः घटः विशेष्यं घटत्वञ्च प्रकारः। अयमेव प्रकारीभूतः धर्मः भावः जातिर्वा त्वतलप्रत्ययाभ्याम् उच्यते। तद्धि घटत्वविशिष्टा या जातिः तया अवच्छिन्नः घटः इति पदार्थविशेष इति बोधः भवति। अत्र विशेष्यता घटनिष्ठा प्रकारता च घटत्वनिष्ठा। एवञ्च अस्मिन् बोधे घटः विशेष्यतया विषयः घटत्वं तु प्रकारतया विषयः। यतो हि ज्ञाने प्रकारता विशेष्यता संसर्गता इति त्रिविध विषयता भवति। समानरीत्या गुडपद उच्चारणे गुडत्वविशिष्टा या जातिः तया अवच्छिन्नः गुडपदवाच्यः कश्चित् पदार्थविशेषः। तत्र गुडत्वाख्या जातिः प्रकारतया भासमानः धर्मः। यद्यपि गुडः मधुरः भवति तस्मात् मधुरत्वमपि तत्र प्रकारः, तथापि यद्धर्म प्रकारक वृत्तिज्ञानं तद्धर्म प्रकारकस्यैव बोधः तेन प्रकृते गुडत्व प्रकारक बोधः एव भवति। मधुरत्वं तु गुडः मधुरः इक्षु विकारत्वात् इति अनुमानेन ज्ञान विषयः न तु शब्देन। तस्मात्
गुड इति पद उच्चारिते गुडत्वस्य गुड इत्यस्य च शाब्दबोधे भानं न तु मधुरत्वस्य इति निरूपितम्। अधुना तद्धर्मावच्छिन्न तद्विषयक शाब्द बुद्धित्वा अवच्छिन्नं प्रति तद्धर्मावच्छिन्न निरूपित वृत्ति विशिष्टं ज्ञानं हेतुः इति कार्यकारण भावः अस्माभिः यः उक्तः तत्र पदकृत्यं पश्यामः। तत्र प्रथमः प्रश्नः शाब्दबोधीय कार्यकारण भाव स्वरूपे पदकृत्ये प्रथमः प्रश्नः अयं भवति तद्धर्मावच्छिन्न इत्यपेक्षया तद्विषयक शाब्द बुद्धित्वावच्छिन्नं प्रति तद्धर्मावच्छिन्न निरूपित वृत्ति विशिष्ट ज्ञानं हेतुः इति मात्रं कार्यकारण भाव स्वरूपं भवतु। कार्यदले तद्धर्मावच्छिन्नमिति विशेषण पदस्य निवेशः किमर्थः इति प्रश्नः। तत्र समाधानं यदि केनचित् पुरुषेण विशेषण विशेष्य भावः विपरीततया गृहीतः अर्थात् घटे विशेषण ज्ञानं घटत्वे च विशेष्य ज्ञानं तस्य जातम्। इतः प्राग् अस्माभिः निरूपितम् आसीत् तस्मर्यताम् घट इति उच्चारिते घटः विशेष्यं भवति घटत्वं च प्रकारः। परन्तु येन केनचित् पुरुषेण विपरीततया यदि बोधः स्वीकृतः चेत् घटे तस्य विशेषण ज्ञानं घटत्वे च विशेष्य ज्ञानं तस्य जातम्। एवञ्च घटे विशेषण ज्ञानं घटत्वे च विशेष्य ज्ञानं तस्य जातं तर्हि घटपदं घटावच्छिन्न घटत्वे शक्तमिति ज्ञानात् घटत्व विशिष्ट विपरीत बोधवारणाय तद्धर्मावच्छिन्नमिति विशेषण पदं योजनीयं कार्यदले। तद्धर्मावच्छिन्न इति विशेषण पदे योजिते तु तद्धर्मावच्छिन्नत्वस्य घटे एव संभवात् घटत्वे तदभावात् न विपरीत बोधः। यतः धर्मो नाम प्रकारीभूतः जातिः इत्युच्यते। तेन घटत्वाख्येन धर्मेण अवच्छिन्नः घट एव भवति। तस्मात् घटत्वमेव प्रकारः इत्युक्ते विशेषणं घटः इत्युक्ते विशेष्यम् इति विपरीतबोधः न भवति तद्धर्मावच्छिन्न इति कार्यदले विशेषणदानेन। एवं तर्हि तद्धर्मावच्छिन्न विषयक शाब्द बुद्धित्वावच्छिन्नं प्रति तद्धर्मावच्छिन्न निरूपित वृत्ति विशिष्ट ज्ञानं हेतु इति कार्यकारण भाव स्वरूपे ज्ञानं वृत्ति विशिष्टत्वेन विशेष्यते। अत्र कारणदले वृत्ति वैशिष्ट्यं कीदृशम् इति चेत् इदं ज्ञातव्यं वृत्ति विशिष्ट ज्ञानम् इत्यत्र ज्ञाने वृत्ति वैशिष्ट्यं संबंधद्वयेन बोध्यम्। तत्र आद्यः स्वविषयक उद्बुद्ध संस्कार सामानाधिकरण्य संबंधः, द्वितीयस्तु स्वाश्रय पद विषयकत्व संबंधः। उभयत्र स्वपदेन वृत्तिः स्वीकार्या। तत्र प्रथमस्य अर्थः एवमुच्यते स्वविषयक उद्बुद्ध संस्कार सामानाधिकरण्य संबंधः इत्युक्तं खलु। तत्र स्वविषयकः नाम स्वसंबद्धः नाम वृत्ति विषयकः यः उद्बुद्धः जागृतः संस्कारः नाम पूर्वानुभवजन्यं ज्ञानं तेन सामानाधिकरण्यम् उद्बुद्ध संस्कारस्य पदज्ञानस्य च एकाधिकरणं वृत्तेः। यतोहि सामानाधिकरण्यं नाम एकाधिकरण वृत्तित्वमिति। अस्य अयमर्थः अयं भावः भवति यत्र श्रोतुः पदस्य श्रावण प्रत्यक्षं वृत्तेश्च संस्कारजन्य स्मरणात्मकं ज्ञानं जातं तत्र पदरूपे विषये विषयता संबंधेन वृत्ति विषयक उद्बुद्ध संस्कारः पदज्ञानं च वर्तते। उभयोरपि ज्ञानयोः पद विषयकत्वेन सामानाधिकरण्यं नाम पदरूप एकाधिकरण वृत्तित्वं वर्तते। यतः उभयविध ज्ञानं पद विषयकमेव। अयं स्वविषयक उद्बुद्ध संस्कार सामानाधिकरण्य संबंधः एतदर्थम् आवश्यकं यद्यत्र एकस्य वृत्तिज्ञानं वर्तते अपरस्य तु पदज्ञानं तत्र वृत्तिज्ञान पदज्ञानयोः सामानाधिकरण्याभावात् शाब्दबोधः नैव भवति। अन्यथा
घट इति पदेन किमुच्यते कम्बुग्रीवादिमान् इति वृत्तिज्ञानम् अपरस्य वर्तते। परन्तु कम्बुग्रीवादिमान् पदार्थ एव घटपदवाच्यः इति पदज्ञानं तस्य नास्ति। तर्हि एतादृशे स्थले सामानाधिकरण्याभावात् शाब्दबोधः नैव भवति इति प्रथमसम्बन्धस्य फलम्। द्वितीयस्य तु अयमर्थः स्वाश्रयं नाम स्वस्याः वृत्तेः आश्रयं यत् पदं तद्विषयकत्वम् अर्थात् यत् पदं वृत्तेः आश्रयभूतं तदेव पदं पदज्ञानस्यापि विषयः स्यात्। अन्यथा श्रोतुः सत्यपि वृत्तिज्ञाने तदाश्रयभूत पदस्य ज्ञानाभावे शाब्दबोध एव न स्यात्। तेन शाब्दबोधे स्वविषयक उद्बुद्ध संस्कार सामानाधिकरण्य संबंधः स्वाश्रय पदविषयकत्व संबंधश्च एतदुभयमपि आवश्यकम्। एतदुभय संबंधेन ज्ञाने वृत्तेः वैशिष्ट्यम् आवश्यकम्। तत्र प्रथम संबंधस्य फलम् प्रथम संबंध स्वीकारादेव अगृहीत वृत्तिकस्य नाम वृत्तिज्ञानरहितस्य पुरुषस्य शाब्दबोधो नैव भवति। यतः वृत्तिविषयक संस्कारः तस्य नास्ति। अतः यथा कस्यचित् पुरुषस्य घटपदस्य कस्मिन्नर्थे शक्तिः इति यदि तेन न गृहीतं तर्हि तद् घटपदश्रवणानन्तरमपि तस्य बोधो न भवति, नैव संभवति च। एवमेव उद्बुद्ध संस्कारः इत्यस्य तु इदं फलं यत् विस्मृतवृत्तिकस्यापि गृहीतापि वृत्तिः विस्मृता येन तादृशस्य विस्मृतवृत्तिकस्यापि शाब्दबोधो नैव भवति। तादृशस्य उद्बुद्ध संस्कारः नास्ति इत्यतः। अत्र हि केनचित् घटपदस्य कस्मिन्नर्थे शक्तिः इति ज्ञात्वापि विस्मृता शक्तिः, नाम आदौ तस्य बोधः आसीत्, नाम घटपदेन कम्बुग्रीवादिमान् कश्चन पदार्थः उच्यते, परन्तु कालान्तरे सः व्यस्मरत्। तर्हि घटमानय इत्यादि स्थलेषु घटपदं श्रुत्वापि यतः तस्य वृत्तिज्ञानम् अधुना नास्ति, तेन विस्मृतमिति हेतोः उद्बुद्ध संस्काराभावात् पदं श्रुत्वापि तस्य बुद्धौ न स्फुरति, नाम अस्य पदस्य एतस्मिन्नर्थे शक्तिः मया ज्ञाता आसीत्। एवमेव द्वितीय संबंधस्य स्वाश्रय इत्यादिकं यदुक्तं तस्य फलमुच्यते। यत्पदं श्रुतं तदेव पदम् अजानतः पुरुषस्यापि शाब्दबोधो नैव भवति। किं तत्र पदं श्रुतं तदेव पदम् अजानतः पुरुषस्यापि शाब्दबोधो नैव भवति, यतः तत्र पदे विषयतया पदज्ञानं वर्तते। तस्मात् यदि श्रूयमाण पदविषयकं ज्ञानमेव तस्य नास्ति चेत् को वा बोधः स्यात् तस्य। यदि कश्चित् पुरुषः हस्तचेष्टादि संकेतेनापि अर्थं ज्ञातुं समर्थः, परन्तु पदज्ञानं तु तस्य नास्ति, तर्हि अपि तस्य शाब्दबोधः नैव भवति। अधुना पुरतः कश्चन विद्यमानः वर्तते, तं प्रति हस्तसंकेतेन कश्चन पदार्थः तत्र घटपदार्थः वर्तते, तदानेतुम् एवम् उच्यते, सः आनयति। परन्तु घटमानय इति कथने यदि तस्य घटपदस्य कम्बुग्रीवादि मते नाम संकेतिते पदार्थे शक्तिः नास्ति चेत् सः घटं नानयति, तत्र प्रवृत्तिरेव न भवति तस्य। तदेव उच्यते, यदा केनचित् वृद्धेन कञ्चित् बालं प्रति पुरः विद्यमानं घटमुद्दिश्य तद्घटमानयितुं हस्तसंकेतः कृतः, तावता सः बालः घटमानयति, पर अयं पदार्थः घटपदवाच्यः इति तद्वाचकं घटमिति पदम् अजानतः तस्य घटपदश्रवणेन बोधः नैव भविष्यति। तत्र पुनः प्रश्नः क्रियते, स्वाश्रय पदविषयकत्व संबंधः इति द्वितीय संबंधे
स्वाश्रयत्व निवेशस्य अर्थात तद्धर्मावच्छिन्न निरूपित वृत्त्याश्रयत्वस्य किं फलम् इति प्रश्ने समाधानम् उच्यते। नाम द्वितीय संबंधे यदि स्वाश्रयत्व निवेशः न क्रियते तर्हि घटपदं श्रुत्वा शब्दाश्रयत्वेन उपस्थितस्य आकाशस्य बोधोऽपि स्यात्। यतः शब्दगुणाश्रयः आकाशः, शब्दः समवाय संबंधेन आकाशे भवति इत्यर्थः, गुणगुणिनोः समवायात्। अतः घटादि शब्दं श्रुत्वा तदाश्रयभूत आकाशस्यापि बोधवारणाय स्वाश्रयत्व निवेशः क्रियते। कृते तु स्वाश्रयत्व निवेशे घटपदे आकाशत्वावच्छिन्नार्थ निरूपित वृत्त्याश्रयत्वं नास्ति इत्यतः घटपदात् न आकाशबोधः। आकाशत्वावच्छिन्नार्थ निरूपित वृत्त्याश्रयत्वं तु आकाशपदस्यैव वर्तते, न तु घटपदस्य। अतः स्वाश्रयत्व संबंधः इति तत्र निवेश्यते। एवमेव घटपदस्य उच्चारयिता चैत्रः तत्पद उच्चारणकर्ता वर्तते। यः उच्चारयति सः उच्चारणकर्ता खलु। अतः सः तत्पदस्य जनकः जातः। तर्हि घटपदश्रवणेन तत्पदोच्चारणकर्तुरपि बोधो भवतु इति चेत् तथा वक्तुं न शक्यते। यतः तत्पद उच्चारणकर्तुः चैत्रस्य बोधस्तु चैत्रत्व धर्म विशिष्ट चैत्र शब्दात् एव संभवति। घटपदन्तु घटत्वावच्छिन्ने घटे शक्तः न तु चैत्रत्वावच्छिन्ने चैत्रे। इदमत्र ज्ञातव्यं विस्मृत वृत्तिकस्य शाब्दबोधः नैव भवति इत्युक्तम्। तस्य स्मरणस्यैव अभावात् संस्कारोऽपि नोदेति। एतादृश संस्कारस्य अनुमानं वृत्तेः या स्मृतिः तद्वारा वृत्तिस्मृतेस्तु अनुमानं शाब्दबुद्धि द्वारा। इदमत्र ज्ञातव्यं विस्मृतवृत्तिकस्य शाब्दबोधः नैव भवति इत्युक्तम्। तस्य स्मरणस्यैव अभावात् संस्कारोऽपि नोदेति। एतादृश संस्कारस्य अनुमानं वृत्तेः या स्मृतिः तद्वारा। वृत्तिस्मृतेस्तु अनुमानं शाब्दबुद्धि द्वारा। संस्कारः यद्यपि न प्रत्यक्ष विषयः तथापि तस्य किमपि कारणं स्यादेव। यतः कारणं विना किमपि कार्यं लोके नैव जायते। शाब्दबोधस्तु प्रत्यक्ष विषयः। तर्हि शाब्दबोधरूपकार्यस्य कारणं वृत्तिस्मृति इति अंगीकार्यम्। यतः वृत्तिस्मृतिरस्ति ततः संस्कारोऽपि तस्याः कारणमिति अंगीकार्यम्। अतएव संस्कारजन्यं ज्ञानं स्मृतिरित्युच्यते। एवञ्च वृत्तिस्मृतेः संस्कारस्य अनुमानं भवति इति स्पष्टं ज्ञायते। अत्र चित्रे भवद्भिः ज्ञातुं शक्यते। एकस्मिन् पक्षे कार्यम् अपरस्मिन् पार्श्वे कारणमिति लिखितं। तत्र कार्यं नाम शाब्दबोधः, शाब्दबोधरूपि कार्यं तत्प्रति वृत्तिस्मृतिः कारणं, वृत्तिस्मृतिः यत् कार्यमस्ति तत्प्रति संस्कारः कारणमिति। इत्यनया रीत्या शाब्दबोध कार्यकारणभाव विषयकः विषयः समाप्तः। अधुना प्रथमं प्रकरणं शक्तिनिरूपणम् इत्युक्तमासीत् खलु। तत्र शक्तेः किं स्वरूपम् इति अधुना आरभ्यते। एतावता प्रबन्धेन शाब्दबोधं प्रति वृत्तिः कारणं भवति इति विस्तरेण अस्माभिः ज्ञातं। सा च वृत्तिः त्रिविधा भवति। तथा हि शक्तिः लक्षणा व्यञ्जना च। चित्रे पश्यन्तु, वृत्तिः इत्युक्ते शक्तिस्वरूपा, लक्षणास्वरूपा, व्यञ्जनास्वरूपा च। अत्र शंका जायते यद् विशेष ज्ञानं प्रति सामान्य ज्ञानस्य आदौ अपेक्षणात् वृत्तित्व सामान्यं नाम वृत्तिर्नाम का इत्यनुक्त्वा कथं साक्षात् तद्भेदान् ग्रंथकारः निरूपयितुम् उपक्रमते इति चेत् अत्र कथयामः यत् पदपदार्थ संबंध रूप एव वृत्ति सामान्य पदार्थः प्रसिद्धः। अतः विशिष्य
तत्स्वरूपम् अनुक्त्वा एव ग्रंथकारः तद्विशिष्टान् भेदान् कथयति। शक्ति लक्षण व्यंजनासु वृत्तित्वं हि सामान्य धर्मः। शक्तित्व लक्षणात्व व्यंजनात्व रूपाश्च विशेष धर्माः। तत्र शक्ति लक्षण व्यंजना रूप भेदेषु प्रथमः यः शक्ति नामकः भेदः तस्य स्वरूप विषयेपि भिन्न भिन्न शास्त्रकाराणां मतानि पृथक् पृथक् वर्तन्ते। तत्स्वरूपं न्यायमते किमिति आदौ विचार्य अग्रे अस्माकं वैयाकरणानां मते शक्ति स्वरूपं किमिति ज्ञास्यामः। यतः शास्त्रे इमां रीतिम् अनुसरन्ति सर्वे। यत् पूर्वपक्षम् आदौ निरूप्य तत्र प्रसक्तान् दोषान् प्रदर्श्य अन्ते स्वीयशास्त्रानुसारेण दोषमार्जन पुरस्सरं सिद्धान्तपक्षम् उपस्थापयन्ति। तद्रीत्या प्रकृतेपि नैयायिकमतमनूद्य तद्दूषयित्वा वैयाकरणमतं निरूपयिष्यति ग्रन्थकारः। नैयायिकमते शक्तिस्वरूपं किमिति अधुना निरूपयामः। अत्र तार्किकाः अस्मात् शब्दादयमर्थो बोद्धव्यः इत्याकारा, इदं पदम् इममर्थं बोधयतु इत्याकारा वा ईश्वरेच्छा शक्तिः लाघवात् सैव संकेतः संबन्धः इति कथयन्ति। अस्य अयमाशयः नैयायिकाः ईश्वर इच्छारूपां शक्तिं स्वीकुर्वन्ति। सा द्विविधा। अस्मात् शब्दादयमर्थो बोद्धव्यः इत्याकारा पदप्रकारक अर्थविशेषिका। इदं पदम् इममर्थं बोधयतु इत्याकारा तु अर्थप्रकारक पदविशेषिका। अत्र इत्थं समन्वयः अस्मात् नाम उच्चार्यमाण घटपदात् अयमर्थः जात्याकृति विशिष्टः व्यक्तिरूपः कंबुग्रीवादिमान् पदार्थः बोद्धव्यः ज्ञातव्यः इत्यर्थः। अत्र प्रथमलक्षणे अस्मादिति इदं शब्दात् उच्चार्यमाणस्य पदस्य परामर्शः क्रियते। तस्य च अभेदेन विशेषण विशेषभावेन शब्दे अन्वयः। शब्दशब्दोत्तर पंचमी विभक्तेः जन्यत्वम् अर्थः। तत्र जन्यत्वे शब्दस्य निरूपितत्व संबंधेन अन्वयः, जन्यत्वस्य च बोद्धव्य पदघटक बुधधात्वर्ते बोधे आश्रयता संबंधेन अन्वयः। बोधस्य च निरूपितत्व संबंधेन तव्य प्रत्ययार्थ विषयतायाम् अन्वयः, विषयतायाश्च स्वरूप संबंधेन अर्थे अन्वयः। तथा च समुदितार्थ एवं फलति। इदं नाम उच्चार्यमाणा, इदम अभिन्न शब्द निरूपित जन्यतावद् बोध निरूपित विषयतावान् नाम विषयताश्रयः अर्थः इति पद प्रकारक अर्थ विशेषिका ईश्वर इच्छा शक्तिः। एवमेव द्वितीय लक्षणे इमं पदम् इममर्थं बोधयतु इत्यत्र इदं नाम उच्चार्यमाणं पदं घट इति पदम्, इमं नाम निर्दिश्यमानम् अर्थं कंबुग्रीवादिमत् पदार्थं बोधयतु जनयतु इति समन्वयः। अत्रापि इदं शब्देन उच्चार्यमाण पदस्य परामर्शः, तस्य च अभेदेन विशेषण विशेष्यभावेन पदे अन्वयः। इममित्यत्र इदं शब्देन अर्थस्य परामर्शः, इदं शब्दार्थस्य अर्थेन अभेदान्वयः। द्वितीयार्थः विषयत्वम्। तत्र विषयत्वे अर्थस्य निष्ठत्व संबंधेन अन्वयः, विषयत्वस्य च निरूपकत्व संबंधेन बुधधात्वर्थे बोधे अन्वयः। बोधस्य च निरूपितत्व संबंधेन जनकत्वे रूपे आख्यातार्थे अन्वयः, जनकत्वस्य च स्वरूप संबंधेन पदे अन्वयः। तेन इदं नाम निर्दिश्यमानम् अर्थनिष्ठ विषयता निरूपक बोधनिष्ठ जन्यता निरूपक जनकतावत् पदम् इति अर्थ प्रकारक पद विशेषिका ईश्वर इच्छा शक्तिरिति फलति। एवंच पद प्रधान एतत् पदजन्यः बोधः एतदर्थनिष्ठ विषयता निरूपको भवतु इति बोध विशेषिका, तथा च एतदर्थनिष्ठा विषयता एतत् पद जन्य बोध निरूपिता भवतु इति विषयता विशेषिका नानाविधा ईश्वर इच्छा शक्तिरित्याशयः। अत्र शब्द प्रकारक अर्थ विशेषिका अर्थ प्रकारक पद विशेषिका च या ईश्वर इच्छा तस्याः एव संकेत रूपेण ग्रहणात् शक्ति संकेतयोः ऐक्येन लाघवञ्च वर्तते। अन्यथा पदार्थ द्वयरूप कल्पनया गौरवं स्यात्। इत्थं तमेव ईश्वर इच्छा रूपं संकेतं
पदपदार्थयोः सम्बन्धं शक्तिं मन्यन्ते नैयायिकाः। अत्र प्रश्नः उक्तरीत्या विषयता संबंधेन इच्छावत्वमेव वाचकत्वं वाच्यत्वं वा वक्तव्यं। तस्य इच्छावत्वस्य इच्छा विषये पदे अर्थे संबंधे बोधे सर्वत्र सत्वात् पदस्य अर्थस्य च वाचकत्व वाच्यत्व व्यवस्थायाः निर्णयः कथं भवेत्? अयं भावः प्रश्नस्य। उक्त ईश्वर इच्छायां घटकीभूतेषु पदे अर्थे संबंधे बोधे सर्वेषु ईश्वर इच्छा विषयता संबंधेन वर्तते। यतः एते सर्वेपि पदार्थाः ईश्वर इच्छायां विषयाः। एवञ्च विषयता संबंधेन ईश्वर इच्छावत्वमेव वाच्यत्वं वाचकत्वं वा वक्तव्यं। तथा सति कथमुच्यते पदस्यैव वाचकत्वम् अर्थस्यैव वाच्यत्वमिति? अत्र उत्तरं यद्यपि पूर्वोक्तरीत्या पदम् अर्थो बोधश्च त्रयः एव शक्तेः विषयः, तथापि शाब्दबोधस्य प्रत्यक्षतया जनकत्वेन पदमेव वाचकत्वं बोधविषयत्वेन अर्थ एव वाच्यः इति न कोऽपि क्लेशः वाच्यवाचक व्यवस्थायाम्। ईश्वर इच्छारूप बोधनिष्ठाया जन्यता वर्तते, तन्निरूपिताया जनकता तज्जनकताश्रयः शक्तिविषयः पदमेव वाचकम्। एवमेव पदजन्यो यो बोधः तद्विषयरूपः यच्छक्तेर्विषयः यः अर्थः स एव वाच्यः इति सर्वं सुस्थम्। परन्तु पुनः प्रश्नः क्रियते अत्र, लोके गामानय इत्यादि व्यवहार दर्शनेन शक्तिग्रहः वाक्ये एव भवति न तु पदे। तर्हि पदस्य वाचकत्वं कथमुच्यते इत्युक्ते अत्र समाधानं, यद्यपि लोके गामानय इत्यादि व्यवहारात् प्रथमं शक्तिग्रहः संकेतज्ञानं वाक्ये एव भवति, तथापि प्रक्रिया निर्वाहाय वाक्यांशत्वेन कल्पिताभ्याम् आवाप उद्वापाभ्यां, तत्र आवापो नाम पदान्तर स्वीकारः, उद्वापो नाम विद्यमान पद परित्यागः, एवञ्च कल्पिताभ्याम् आवाप उद्वापाभ्यां तेषु तेषु गाम आनय इत्यादि पदेषु शक्तिग्रहः क्रियते। यथा गामानय इति वाक्ये आंगः प्रक्षेपेण गोः आनयन रूपार्थः स्वीक्रियते, आंगः निष्कासनेन गोः नयनमिति अर्थः स्वीक्रियते। तद्वदेव वाक्ये अपि प्रथमं शक्तिग्रहः, ततः कस्यचित् पदस्य त्यागेन अवशिष्टे एकस्मिन्नपि पदे शक्तिग्रहः जायते। अनया रीत्या नैयायिक मते शक्तिस्वरूपं किम् इति निरूपितं। सम्प्रति ग्रंथकारः नैयायिक मत खंडनाय प्रवर्तते। तदित्थं नैयायिकोक्तः ईश्वर इच्छा शक्तिः एव संकेतः स एव संबंधश्च इति तन्मतम् अयुक्तम्। यतः शक्तिरूपत्वेन अभिमतायाः ईश्वर इच्छायाः संबंधित्वेन यौ शब्दार्थौ गृहीतौ तयोर्मध्ये आश्रयतायाः आधाराधेय भावस्य नियामकत्वम् इच्छायाः नास्ति। तेन अयं संबंधः एव न संभवति। यतः संबंधो हि संबंधी द्वय भिन्नत्वे सति दिष्टत्वे च सति आश्रयतया विशिष्ट बुद्धि नियामकः इति अभियुक्तैः उच्यते। यथा घटवद्भूतलम् इत्यादौ संयोग रूपः संबंधः संबंधिभ्यां घटभूतलाभ्यां भिन्नः, द्विष्ठः घटभूतल उभयनिष्ठः, घटनिरूपित संयोगाश्रय भूतलम् इति विशिष्ट बुद्धि नियामकश्च। तद्वत् नात्र घटशब्दः इच्छावान् नापि तस्य अर्थः इच्छावान्। इच्छा हि चेतनस्य धर्मः। घटादिषु अचेतनेषु तस्याः अभावः स्पष्ट एव। तेन ईश्वर इच्छा न संबंधः। संबंधो हि संबंधिभ्यां भिन्नः उभय संबंध्याश्रितः एकश्च, स च संबंधः इच्छायां नास्ति एव इति कृत्वा नैयायिकोक्तरीत्या ईश्वर इच्छा शक्तिः स एव संकेतः संबंधः इति यदुक्तं तद् न युज्यते इत्यनया रीत्या नैयायिकमतखण्डनं जातम्। पाठश्च अयं समाप्तः। अधुना संग्रहेण
अद्य पाठे यद्यत् प्रतिपादितं तस्य सर्वस्यापि पुनरेकवारं कथनं करिष्यते। लोके प्राधान्येन हि परमात्मकस्य यथार्थभूतस्य ज्ञानस्य सिद्धये चत्वारि करणानि प्रधानतया सम्मतानि प्रत्यक्षानुमान उपमान शब्दाः प्रमाणानि इति गौतमेन उक्तत्वात्। तत्र शब्दस्य वृत्त्याश्रयत्वात् तस्य च प्रमाणभूतस्य प्रसंगात् आप्तोपदेशरूपः शब्दः एव प्रमाणमिति शब्दलक्षणपुरस्सरं प्रतिपादितम्। आप्तस्तु यथार्थवक्ता रागादिवशादपि यः नान्यथावादी भवति ततः शब्दस्य ज्ञानजनकत्वेन जायमानं बोधं प्रति अवश्यं कारणेन केनचित् भाव्यमिति लोकसिद्धानुभवात् अनवैव्यतिरेकाभ्यां कारणमन्विष्य कार्यकारणभावः कश्चन कल्पितः। स च तद्धर्मावच्छिन्न विषयकशाब्दबुद्धित्वावच्छिन्नं प्रति तद्धर्मावच्छिन्न निरूपित वृत्तिविशिष्टज्ञानं हेतुः इति स्वरूपपरः। तदनुसारेण शब्दश्रवणानन्तरं शब्दनिरूपितवृत्तेः ज्ञानवतः एव पुरुषस्य बोधो जायते, न तु वृत्तिज्ञानरहितस्य पुरुषस्य इत्यपि निरूपितम्। तेन यद्धर्मप्रकारकवृत्तिज्ञानं तद्धर्मप्रकारकस्यैव बोधः। अतएव गुड इत्युक्ते तत्र विद्यमानगुडत्वजातिरूपधर्मः एव प्रकारतया बोध्यते, न तु मधुरत्वम्। मधुरत्वं तु गुडः मधुरः इक्षुविकारत्वात् इति अनुमानेन ज्ञानविषयः, न तु शब्देन। तदनन्तरं कार्यकारणभावस्वरूपे दलसार्थक्यं निरूपितम्। वृत्तिविशिष्टज्ञानमित्यत्र ज्ञाने वृत्तिवैशिष्ट्यं सम्बन्धद्वयेन बोध्यं। तत्र आद्यः स्वविषयक उद्बुद्ध संस्कार सामानाधिकरण्य संबंधः, द्वितीयः स्वाश्रय पदविषयकत्व संबंधः, उभयत्र स्वपदेन वृत्तिः स्वीकार्या, तस्मादेव अगृहीत वृत्तिकस्य विस्मृत वृत्तिकस्य बोधो न, तथा च द्वितीय संबंधे स्वाश्रयत्व निवेशेन घटपदात् न आकाशबोधः। एवंच या शाब्दबोधं प्रति कारणीभूता वृत्तिः सा शक्ति लक्षणा व्यंजना भेदा त्रिविधा। तत्र नैयायिकाः ईश्वर इच्छारूपां शक्तिं स्वीकुर्वन्ति। सा द्विविधा, अस्मात् शब्दात् अयमर्थो बोद्धव्यः इत्याकार पदप्रकारक अर्थविशेषिका, इदं पदम् इममर्थं बोधयतु इत्याकार अर्थप्रकारक पदविशेषिका च। तत्र यद्यपि पदम् अर्थो बोधश्च त्रयः एव शक्तेः विषयाः इति, तथापि शाब्दबोधस्य प्रत्यक्षतया जनकत्वेन पदमेव वाचकम्, बोधविषयत्वेन अर्थ एव वाच्यः इति न कोऽपि क्लेशः वाच्यवाचक व्यवस्थायाम् इत्यपि सम्यक्तया अस्माभिः निरूपितम्। एवंच नैयायिकोक्तः ईश्वर इच्छा रूपशक्ति एव संकेतः, स एव संबंधः इति नैयायिकेन स्वमतं प्रदर्शितं, तन्मतम् अयुक्तम् इति ग्रंथकारेण अग्रे खंडितम्। यतः शक्तिरूपत्वेन अभिमतायाः ईश्वर इच्छायाः संबंधित्वेन यौ शब्दार्थौ गृहीतौ तयोः मध्ये आश्रयतायाः आधाराधेय भावस्य नियामकत्वम् इच्छायाः नास्ति। तेन अयं संबंध एव न संभवति। यतः संबंधो हि संबंधिद्वय भिन्नत्वे सति दुष्टत्वे च सति आश्रयतया विशिष्ट बुद्धि नियामकः इति अभियुक्तोक्त्या। इत्येतावता अयं पाठः समाप्तिमगात्। शुभमस्तु।